ॐ श्रीगुरुभ्यो नमः। శ్రీమద్భగవద్గీత 15వ అధ్యాయం పురుషోత్తమ యోగం. ఈ పురుషోత్తమ యోగమునందు పురుషోత్తముడు అగు భగవానుని గుణ ప్రభావ స్వరూపములు వర్ణింపబడినవి. క్షేత్రము క్షేత్రజ్ఞుడు పురుషోత్తములను వర్ణించి క్షేత్రక్షేత్రజ్ఞుల కంటే భగవానుడు ఏ విధంగా ఉత్తముడు, ఆయన పురుషోత్తమునిగా పిలువబడుటకు కారణమేమి, ఆయనను పురుషోత్తమునిగా తెలుసుకొనుట వలన కలుగు ప్రయోజనమేమి, ఆయన మనకు ఏ విధంగా లభ్యమగును మొదలగు విషయాలు వివరింపబడినవి. 1వ శ్లోకము. శ్రీ భగవానువాచ ఊర్ధ్వమూలమధఃశాఖమశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద స వేదవిత్. శ్రీ భగవానుడు చెప్పెను, దేనికి వేదములు ఆకులుగా ఉన్నవో అట్టి సంసారమను అశ్వత్థ వృక్షమును పైన వేళ్ళు కింద కొమ్మలు కలదిగాను నాశము లేనిదిగాను పెద్దలు చెప్పుదురు. దానిని ఎవరు తెలుసుకున్నారో వారు వేదార్థము తెలుసుకున్న వారగుదురు. శ్రీ భగవానువాచ. श्रीभगवानुवाच. ఊర్ధ్వమూలమధఃశాఖం. ऊर्ध्वमूलमधः शाखम्. ఊర్ధ్వమూలమధఃశాఖం. ऊर्ध्वमूलमधः शाखम्. అశ్వత్థం. अश्वत्थं. ప్రాహురవ్యయం. प्राहुरव्ययम्. అశ్వత్థం ప్రాహురవ్యయం. अश्वत्थं प्राहुरव्ययम्. ఊర్ధ్వమూలమధఃశాఖమశ్వత్థం ప్రాహురవ్యయం. ऊर्ध्वमूलमधः शाखमश्वत्थं प्राहुरव्ययम्. ఛందాంసి. छन्दांसि. యస్య. यस्य. పర్ణాని. पर्णानि. ఛందాంసి యస్య పర్ణాని. छन्दांसि यस्य पर्णानि. యస్తం. यस्तं. వేద స. वेद स. వేదవిత్. वेदवित्. యస్తం వేద స వేదవిత్. यस्तं वेद स वेदवित्. ఛందాంసి యస్య పర్ణాని యస్తం వేద స వేదవిత్. छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्. శ్రీ భగవానువాచ. श्रीभगवानुवाच. ఊర్ధ్వమూలమధఃశాఖం. ऊर्ध्वमूलमधः शाखम्. ఊర్ధ్వమూలమధఃశాఖం. ऊर्ध्वमूलमधः शाखम्. అశ్వత్థం. अश्वत्थं. ప్రాహురవ్యయం. प्राहुरव्ययम्. అశ్వత్థం ప్రాహురవ్యయం. अश्वत्थं प्राहुरव्ययम्. ఊర్ధ్వమూలమధఃశాఖమశ్వత్థం ప్రాహురవ్యయం. ऊर्ध्वमूलमधः शाखमश्वत्थं प्राहुरव्ययम्. ఛందాంసి. छन्दांसि. యస్య. यस्य. పర్ణాని. पर्णानि. ఛందాంసి యస్య పర్ణాని. छन्दांसि यस्य पर्णानि. యస్తం. यस्तं. వేద స. वेद स. వేదవిత్. वेदवित्. यस्तं वेद स वेदवित्। यस्तं वेद स वेदवित्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। श्रीभगवानुवाच। श्रीभगवानुवाच। ऊर्ध्वमूलमधः शाखम्। ऊर्ध्वमूलमधः शाखम्। अश्वत्थं प्राहुरव्ययम्। अश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि। छन्दांसि यस्य पर्णानि। यस्तं वेद स वेदवित्। यस्तं वेद स वेदवित्। श्रीभगवानुवाच। श्रीभगवानुवाच। ऊर्ध्वमूलमधः शाखम्। ऊर्ध्वमूलमधः शाखम्। अश्वत्थं प्राहुरव्ययम्। अश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि। छन्दांसि यस्य पर्णानि। यस्तं वेद स वेदवित्। यस्तं वेद स वेदवित्। श्रीभगवानुवाच। श्रीभगवानुवाच। ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम्। ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। श्रीभगवानुवाच। श्रीभगवानुवाच। ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम्। ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। श्रीभगवानुवाच। ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। श्रीभगवानुवाच। ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। श्रीभगवानुवाच। ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। श्रीभगवानुवाच। ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। श्रीभगवानुवाच। ऊर्ध्वमूलमधः शाखमश्वत्थं प्राहुरव्ययम्। श्रीभगवानुवाच। ऊर्ध्वमूलमधः शाखमश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। श्रीभगवानुवाच। ऊर्ध्वमूलमधः शाखमश्वत्थं प्राहुरव्ययम्। श्रीभगवानुवाच। ऊर्ध्वमूलमधः शाखमश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। श्रीभगवानुवाच। ऊर्ध्वमूलमधः शाखमश्वत्थं प्राहुरव्ययम्। श्रीभगवानुवाच। ऊर्ध्वमूलमधः शाखमश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। श्रीभगवानुवाच। ऊर्ध्वमूलमधः शाखमश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। श्रीभगवानुवाच। ऊर्ध्वमूलमधः शाखमश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। श्रीभगवानुवाच। ऊर्ध्वमूलमधः शाखमश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। श्रीभगवानुवाच। ऊर्ध्वमूलमधः शाखमश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। श्रीभगवानुवाच। ऊर्ध्वमूलमधः शाखमश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। श्रीभगवानुवाच। ऊर्ध्वमूलमधः शाखमश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। श्रीभगवानुवाच। ऊर्ध्वमूलमधः शाखमश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। श्रीभगवानुवाच। ऊर्ध्वमूलमधः शाखमश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। श्रीभगवानुवाच। ऊर्ध्वमूलमधः शाखमश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। सर्वं श्रीकृष्णार्पणमस्तु।